सर्वेभ्यः नमो नमः. ऐतिहासिक उरुमेसुरकीमे जातिक संविधानेन पंचम वार्षिक महोत्सवे आगन्तव्यः उपस्थितभ्यः सर्वेभ्यः प्रथमं गौरवपूर्वेण स्वागतं करोमि. अस्मिन् अवसरे मुख्य आराधितस्वरूपेण मूलासने विराजमानः निरन्तरं संस्कृतभाषायाः प्रसारार्थं संवर्धनार्थं कार्यं कुर्वन्तः केलनी विश्वविद्यालये संस्कृतः पेरदिगाध्ययनांशे ज्येष्ठमहाचार्य इदुरगारे धम्मरत्न महायतीन्द्रः गौरवपूर्वकेन स्वागतं करोमि. तथा च मम प्रथम संस्कृताचार्य तस्मिन् एव विश्वविद्यालये संस्कृतः पेरदिगाध्ययनांशे वर्तमानांशाधिपति उडवेल रेवती यतीन्द्रः च तस्मिन् एव विश्वविद्यालये कथिकाचार्य बुद्धानन्द यतीन्द्रः च अन्ये यतीन्द्रः च गौरवपूर्वकेन स्वागतं करोमि. तथा च अस्मिन् देशे संस्कृत संभाषण अभ्यास केन्द्रे अध्यक्ष मम संस्कृत संभाषण आचार्य रवीन्द्र जयतुंग आचार्यः अपि स्वागतं करोमि. अन्ये विशिष्टातिथयः च पुराविद्याक्षेत्रे वरिष्ठाः प्राध्यापकाः अन्य कार्यकर्तारः भवन्तः सर्वे अपि स्वागतं करोमि. तथा च आरक्षा अंशे कार्यकर्तारः नियुक्ता प्रतिनिधित्वं कुर्वन्तः माननीयाः सर्वेपि स्वागतं करोमि. भवद्भ्यः सर्वेभ्यः ये भ्रातरः भगिन्यः च अत्र अनुरूपपाठशाला इत्यस्य प्रतिनिधित्वं कुर्वन्ति. भवद्भ्यः सर्वेभ्यः अन्येभ्यः विशिष्टेभ्यः सम्मानितेभ्यः ऐतिहासिक उरुमेसुरकीमे जातिक संविधाने कार्यकर्तारः कलाक्षेत्रे प्रतिनिधित्व सर्वेभ्यः स्वागतं करोमि. अस्मिन् देशे च विदेशेषु च सुप्रकट परिषदाः क्रमेण आकर्षितं कृत्वा तेन देशीय ज्ञानप्रतिपदः अतिप्रतिनिर्मपि अस्माकं लक्ष्यः. पूर्वदिशगृह भाण्डागारम्